समवर्तता पथ्याम्भो विद्धिश्रोत्रात् तथा लोकागमकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवरनवतमसस्तुकारे सर्वाणि रूपाणि विदित्य धीरः नामानि वृत्ताधिपतिमतिगास्ते धाता पुरस्ताद्यमुदा जहारा शक्रप्रविद्वान् विदितस्ततस्वः तमेवं विद्वानमृतयः भवति नान्यः पन्था अजनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते अनादं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् वज्रनखाय विद्महे भीष्मदग्रस्ताय धीमहि तन्नो नारसिंहः प्रचोदयात् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युर्नमाम्यहम् अहो वीर्यमहो शौर्यमहो बाहुपराक्रमः नारसिंहः परं दैवं महो बिलमहो बलम् सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सभोगं विश्वतो वृत्वा अद्य तिष्ठद्दशाङ्गुलम् पुरुषदेवेतकं सर्वं यद्भूतं